शुक्लम् वरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये व्यासम् वसिष्ठनप्तारम् शक्तेः पौत्रमकल्मषम् पराशरात्मजम् वन्दे शुकतातम् तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ओम् नमो विष्णवे, विष्णवे प्रभविष्णवे श्रीवैशम्पाय न उवाच श्रुत्वा धर्माण शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकम् दैवतम् लोके किम् वाप्येकम् परायणम् स्तुवन्तः कङ्कमत्यन्त प्राप्नुयुर्मान शुभम् को धर्मः सर्वधर्माणाम् भवतः परमो मतः किम् जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्म उवाच జగత్ ప్రభు దేవనంతం పురుషోత్తమ స్వన్ నామ సహస్రేణ పురుషస్ సతోత్థి స్మే చాచయన్ నిత్యం భక్త పురుషమవ్యయ్యాయ స్తువన్నమస్యమానస్తమే అనాది నిధనం విష్ణు లోకాధ్యక్షం లోధ్యక్షువన్ నిత్యం సర్వుఃఖాతిగో భ ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् सर्वभूतभवोद्भवम् एष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षम् स्तवैरच्चेन्नरः सदा परमम् यो महत्तेजः परमम् यो महत्तपः परमम् यो महद्ब्रह्म परमम् यः परायणम् पवित्राणाम् पवित्रम् यो मङ्गलानाम् च मङ्गलम् दैवतम् देवतानाम् च भूतानाम् यो व्यप्रिया यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयन् यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नाम् सहस्रस्य वेदव्यासो महामुनिः छन्दो तथा देवो भगवान् देवकी सुतः अमृताम् शुद्भवो बीजम् शक्तिर्देवकी नन्दनः तृसामाहृदयम् तस्य शान्त्यर्थे विनियुज्यते विष्णुम् जिष्णुम् महाविष्णुम् प्रभविष्णुम् महेश्वरम् अनेकरूप दैत्यान्तम् नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुच्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजम् देवकी नन्दनश्रेष्ठेति शक्तिः उद्भवः क्षोभणो देव, देव परमो की की लकं। शांग रथांग इति परमो मन्त्रः चक्रीति कीलकम् शाङ्गधन्वा गदाधर इत्यस्त्रम् रथाङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामासामरः सामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः श्री विश्वरूप इति ध्यानम् श्री महाविष्णु प्रीत्यर्थे सहस्र नाम जपे विनियोगः ध्यानम् श्रीयोर्ङ्गत् प्रदेशे शुचि विलसत् सैकते मौक्तिकानाम् माला क्लुप्ता स्फटिक मणि निभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैर् विरचितैर्मुक्त बीयूष वर्षैः పునీయాదరి నరిన గదాఖ పార్ముకుందూ పాదయ నాభిర్వీర సురనీల చంద్ర సూవ్య నేత్రే కర్ణావాిరో దౌర్ముఖమహనో ఎస్తేయమబ్ద్ది అంతస్థం యొక్క విశ్వం భోగి గంధర్వ గంధర్వైత చిత్రం రం రమ్యదేతన వపుషు విష్ణుమీశం నమామి ॐ नमो भगवते वासुदेवाय शान्ताकारम् भुजग शयनम् पद्मनाभम् सुरेशम् विश्वाधारम् गगनसदृशम् मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमलनयनम् योगि हृध्या गम्यम् वन्दे विष्णुम् भव भयहरम् सर्वलोकैकनाथम् मेघश्यामम् पीतकौशेयवासम् श्रीवत्साङ्कम् कौतुभवद्भासिताङ्गम् पुण्योपेतम् पुण्डरीकाय विष्णुम् वन्दे सर्वलोकैकनाथम् नमः समस्त भूभृते अनेकरूपरूपाय विष्णवे प्रभ विष्णवे सशङ्खचक्रम् स किरीट कुण्डलम् सपीत वस्त्रम् सरसीरुभेक्षणम् सहारवक्षस्थलशोभि कौस्तुभम् नमामि विष्णुम् शिरसा चतुर्भुजम् छायायाम् पारिजातस्य हेम सिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतम् चन्द्राननम् चतुर्बाहुम् श्रीवत् साङ्कितवक्षसम् रुक्मिणी सत्यभामाभ्याम् सहितम् कृष्णमाश्रे को विश्वम् विष्णुर्वशत्कारो भूत भव्य भवत्प्रभुः भूतदृग्भूतवृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानाम् परमागतिः अव्ययुपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदाम् नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वशिवस्थानुर्भूतादिर्निधिरव्ययः ो भक्ता प्रभव प्रभुरीश्वरः स्वयम्भूष्यम्बुरादित्य पुष्कराक्षोमः स्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्पष्टास्थविष्ठस्थविरो ध्रुवः अग्राख्य शाश्वतकृष्टो लोहिताक्षप्रदर्दनः प्रभुतस्त्रिक कुब्धाम पवित्रम् मङ्गलम् परम् ईशान प्राणदप्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रम क्रमः अनुत्तमो दुराधर्ष कृतज्ञकृतिरात्मवान् सुरेशः शरणम् शर्म विश्वरेत प्रजा अधः संवत्सरो प्रत्यय सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरामभ्रुर्विश्वयो निःश्रुतिश्रमाः अमृत शाश्वत स्थाणुर्वराोह मह तपाः सर्वदः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेद वेदाङ्गो वेद वित् ज्यक्ष सुराध्यक्षो धर्माध्यक्ष कृता कृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्टश्चतुर्भुजः भ्राजिष्णुर्भो भोक्ता सहिष्णुर्जगदा अनघो विजयो जेतः विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्रांशु रमोघः सुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुष्यीमानमे आत्मा महादृधृत् महे श्वासो भर्ता श्रीनिवासः सतङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदम्पतिः मरीचिद्दमनोऽहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुगपाः पद्मनाभप्रजापतिः अमृर्त्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षण श्यास्ता विश्रुतात्मा सुरारिभा गुरुर्गुरुतमो धाम सत्यः सत्य, सत्य निमिषो निमिष सग् वाचस्पतिरुदारधीः अग्रणी ब्राह्मणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अधः संवत्तको भङ्गिरहिरोधरणीधरः सुप्रसाद प्रसन्नात्मा विश्वविश्व भुग् सत्कर्ता सत्कृतः साधुर् नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धितः सिद्धि साधनः वृषाही वृषभो विष्णुर्विषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्त श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपश्युपि विष्टप्रकाशनः ओजस्तेजोद्युतिरप्रकाशात्मा प्रतापणः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्राम् शुर्भास्करद्युतिः अमृताम् शुद्भवो भानुः शश बिन्धुः सुरेश्वरः औषधम् जगदत् सेतुः सत्यधर्मपराक्रमः भूतभव्य भवन्नाथ पवन पावनो नलः कामः कामकृत्कान्तः कामः कामप्रद प्रभुः युगाधिकृद्युगामर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्ट शिखण्डी न भुषो वृषः क्रोधः क्रोधकृत्कर्त्रा विश्वबाहुर्महीधरः अच्युत प्रतिथ प्राण प्राणरो वासवानुजः अपाम् निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः स्कन्द स्कन्दधरोधिर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुराजिदेवः पुरन्दरः अशोकस्तारणस्तार शूरश् शौरिर्जनेश्वरः अनुकूलश्च तावत्त पद्मीपद्मनि भेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भः शरीरभृद् महर्धिर् रुद्धो वृद्धात्मा महाक्षोगरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविहरिः सर्वलक्षणलक्षण्यो लक्ष्मीवांसमितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सह महीधरो महाभागो वेगवानमिदाशनः उद्भवः देवः करणम् कारणम् कर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परधिपरमस्पष्टस्तुष्ट पृष्टः शुभेक्षणः रामो विरामो विरतो मार्गो नेयोनयोनयः वीरः शक्तिमताम् श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राणप्राणद प्रणव पृतुः हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुरधोऽक्षजः ऋतुः सुदर्शनकार परमेष्ठी परिग्रह उग्रत् संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानु प्रमाणम् बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूर्धर्म यूपो महामखः नक्षत्र नेमिर्नक्षत्रे क्षमः क्षामः समीहनः यज्ञै ज्यो मेज्ञश्च क्रतुः सत्रम् सदाङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतस्सु मुखः सूक्ष्मस् सुघोषस्सु खडस्सु हृदि मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वापन स्ववशो व्यापीनैकात्मा नैक कर्म हृदि वत्सरो वत्सरो वच्छा वत्सी रत्नद्बोधरेश्वरः धर्म कुग्धर्म दृग्धर्मी सहसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्ति हेमिः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देव भृद्गुरुः उत्तरो गोपतिर्गोक्त्रा ज्ञानगम्यः पुरातमः शरीरभूतभृद्भोक्त्रा कविन्द्रो भूरि दक्षिणः सोमपोमृतपः सोमः पुरुत्पुरु सप्तमः विनयो जयः सत्यसन्धो दाशार्घः सात्व दम्पतिः जीवो विनयिता साक्षी भून्दो मित विक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्घः स्वाभाव्यो जिरामित्र प्रमोदनः आनन्दो नन्दनो नन्दः सत्य धर्मात्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपुरस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृते महावराहो गोविन्दः सुषेणः कनकङ्गनी दुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधास्वाङ्गो जितकृष्णो दृढ सङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् भर वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गति सप्तमः धण्डाखण्ड परशु दारुणो द्रविण प्रदः दिवस्पृक् सर्वो वाचस्पति रयो निजः त्रिसामासाम गत्साम निर्वाणम् भेषजम् भिषज सन्न्यास कृच्छम निष्ठा शान्तिः परायणम् शुभाङ्गः शान्ति दश्रेष्ठा कुवलेशयः गोहितो गोपदे गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेम कृत् शिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीर श्री श्रीनिवास श्रीनिधि श्रीविभावरः श्रीधर श्रीकर श्रेयः श्रीमाल्लोक त्रयाश्रयः स्वक्ष स्वङ्गश्चतानन्दो विचितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अच्युष्मानच्चित् कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नोमित विक्रमः काल त्रिलोकात्मा त्रिलोकेशः केशवक्केशिहा हरिः कामदेवः कामपालः कामीकान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्म कृद्ब्रह्म ब्रह्म ब्रह्म विवर्धनः ब्रह्म विद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकमो महाकर्मा महातेजामहोरगः महाकर्तुर्मयज्ञा महा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूनः पूरहिरा पुण्यः पुण्यकीर्तिरणामयः मनोजवस्तीर्थधरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिस्सत्परायणः शूरसेनो यदुः सन्निवासः सुयामुनः भूता वासो वासुदेवः सर्वासुनिलयोर्नलः दत्तः दत्पदो दृग्तो दुर्धरोधा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्तिः शतानः एको नैकस्य वक्त्र किम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः शून्यो घृता क्षीरचरश्चरः अमानीमानदो मान्यो लोकस्वामी स्वामी सुमेधा मेधजो धन्यः सत्यमेधा वरः प्रग्रहो निग्रहो व्यग्रो गदाग्रजः చతుర్మూర్తిర్బాహుతుర్వ్యూహుర్గతి చతురాత్మా చదుర్భావతుర్వేద విదే కమావత్తో నివృత్త ఆత్మా దుర్జయో దురదిక్రమ దుర్లభో దుర్గమో దుర్గో దురావాసో దురారి శుభాంగోక వర్ధన ఇంద్రకర్మా మహాకర్మా కృత కర్మా ఉద్భవ సుందర సుందర రక్తనాభస్సులోచన अर्को वाजस न शृङ्गी जयन्तः सर्वविद्य सुवर्णबिन्दु रक्षोभ्यः महाह्रदो महादत्तो महाभूतो महानिधिः कुमुद कुन्द पर्जन्य पावनो निलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतो मुखः सुलभः सुव्रतसिद्ध शत्रुजिच्छत्रुधापणः न्यग्रोधो दुम्बरोश्च सहस्राचित् सप्त ऋस्सप्तैधा सप्तवाहनः अमूर्तिरन् घोचिन्त्यो भय हृद्भयनाशनः अनुबृहत्कृष स्थूलो गुण महान् अधृत स्वघृत स्वास्य प्राग्वं भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणः क्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्वं सात्विकः सत्यः सत्य धर्मपरायणः अभिप्रायप्रियार्घोरप्रियकृत्प्रीतिवर्धनः विहाय सगदिर्ज्योतिः सुरुचित्पुत विभुः प्रविर्विरोचनः सूर्यः सवितार विलोचनः अनन्तो हुत अनिर्विण्णः सदामर्षी लोकाधिष्ठानमद्भुतः सनात्सनातनतमत्कपिलः कपिरव्ययः स्वस्ति दः स्वस्ति कृत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरोग्रः कुण्डली चक्री विक्रम यूर्जितशासनः शब्दातिकः शब्दसः शिशिरः शर्वरीकरः अक्रूर पेशलो दक्षो दक्षिणः क्षमिणोम् वरः विद्वत्तमो वीतभयः पुण्यः श्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्रनाशनः वीरः रक्षयः सन्तो जीवनपर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरश्रो गभीरात्मा विदिशोऽव्यादिशो दिशः अनाधिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरङ्गदः जननो जन जन्माधिर्भीमो आधारनिलयो धाता पुष्पहासप्रजागरः ऊर्ध्वरसपथाचार प्राणरप्रणवप्रणः प्रमाणम् प्राणनिलय प्राणभृत्प्राणजीवनः तत्त्वम् तत्त्वविकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपदिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृत्यज्ञे यज्ञभुत्यज्ञसाधनः यज्ञान्तकृद्यज्ञदुह्य मन्नमन्नाद एव च आत्मयो हि स्वयम् जातो वैखाणः सामगायनः देवकीनन्दन स्रष्टाक्षितिशप्पापणाशनः शङ्ख तथाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः इति वनमाली गरीशाङ्गी शङ्खी चक्री चलन्दकी श्रीमान् नारायणो विष्णुर् वासुदेवोऽभिरक्षतु वनमाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गरीशाङ्गी शङ्खी चक्री च नन्दके श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु इतीदम् कीर्तनीयस्य केशवस्य महात्मनः नाम्नाम् सहस्रम् दिव्यानाम् अशेषेण प्रकीर्तितम् य इदम् शृणुयान् नित्यम् यश्चापि परिकीर्तयेत् नाशुभम् प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धन समृद्धस्य सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजा भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रम् वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलम् याति प्राधान्यमेव च अचलाम् श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयम् क्वचिदाप्नोति वीर्यम् तेजश्च विन्दति भवत्य रोगोद्युगिवान् बलरूपगुणान्वितः रोगार्थमुच्यते रोगाद्बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गान्यतितरत्याशु पुरुषः पुरुषोत्तमम् सुवन्नाम सहस्रेण नित्यम् भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेव परायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम् विद्यते क्वचित् जन्म मृत्युजरा व्याधिभयम् नैवोपजायते इवस्तवमधीयानि श्रद्धा भक्ति समन्वितः युज्येतात्म सुख क्षान्तिः श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यम् न लोभो न शुभा मतिः भवन्ति कृतवृङ्ग्यानाम् भक्तानाम् पुरुषोक्तमे द्यौस चन्द्रार्क दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुर गन्धर्वम् स यक्षोरग राक्षसम् कृष्णस्य स इन्द्रियाणि मनोबुद्धिः सत्त्वम् तेजोबलम् धुतिः वासुदेवात्मकान्याहुः क्षेत्रम् क्षेत्रज्ञ एव च सर्वागमानामाचार प्रथमम् परिकल्पते आचार प्रभो धर्मो धर्मस्य प्रभुरच्युतः हृदय पितरो देवामहाभूतानि धातवः जङ्गमाजङ्गमम् चेदम् योगो ज्ञानम् तथा साङ्ख्यम् विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानवेदत् सर्वम् जनाद् एको विष्णुर्महद्भूतम् पृथग्भूतान्यनेकषः स्त्री लोकान् व्याप्यभूतात्मा भुङ्क्ते विश्वभुवव्ययः इमम् स्तवम् भगवतो विष्णो व्यासेन कीर्तितम् प्रवेद्य इच्छेत् पुरुष श्रेयत् प्राप्तुम् सुखानि च विश्वेश्वर भजम् देवम् जगत् प्रभुमव्ययम् भजन्ति ये पुष्कराक्षम् नदे यान्ति पराभवम् नदे यान्ति पराभवम् उन्नम इति अर्जुनोवाच भक्तानामनुरक्तानाम् त्राता भव जनार्दन श्रीभगवानुवाच यो माम् नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयवोन्नम इति व्यास वासनाद्वासुदेवस्य वासिदम् भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते वासुदेव नमोऽस्तुतवोन्नम इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पथ्यते पण्डितैर्नित्यम् श्रोतुमिच्छाम्यहम् प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम राम रामे, दिरमे रामे रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने राम नाम वरानमोन्नम इति ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्र मूर्तये सहस्र पादाक्षि सहस्र सहस्रनाम्ने पुरुषाय शाश्वते सहस्र कोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमोन्नम इति सञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानिर्मतिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मा ये जना प्रयुगासते तेषाम् नित्याभियुक्तानाम् योगक्षेमम् महाम्यहम् परित्राणाय साधूरा विनाशाय च धर्म धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्विष्णाशिथिलाश भीता घोरेशु चधीषु वर्तमाना संकीर्त नारायण शब्द मात्र विमुक्त दुःखा सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् కరోమ సకలం పరస్మై నారాయణాయతి సమర్పయామి